यदि अवसर है प्राप्यता तदा बालिका या फिर बालक वह कार्य कर तुम शक्य किंच पुंस्वात् वरं मन्ये त्रित्वं भोसुरिदो मम यो न देवेन हतः पूर्वं महिषा स दुर्गया हतः इत्युक्त्वा विरमाम्यह। धन्यवादः। एषा आसीत् बालिका रक्षत बालिका पाठयत इति विषयम् आधारीकृत्य भाषण स्पर्धायाः अन्तिमा प्रतिभागिनी मीना। सम्प्रति परिणामस्य घोषणायाः अवसरः। अद्यतनभाषण स्पर्धायाः विजेत्री अस्ति द्वादश कक्षायाः मीना। शीघ्रं विद्यालय वस्त्राणि परिवर्त्य नूतनानि वस्त्राणि परिधार्य अतिथिभ्य पानीयं नय एते अतिथय के अरे पार्श्ववर्तिने ग्रामस्य प्रमुख काशीरामः सपुत्रेण सह तव विवाहार्थम् आयातः। मम पुत्री तत्र गत्वा सम्राज्ञी भविष्यति। परिवर्धापनानि सुनिश्चितोऽयं सम्बन्ध महत् सौभाग्यम्। मम निर्धनस्य पुत्रीं भवन्तः अङ्गीकृतवन्तः। आजीवनमहं भवताम ऋणी। अरे न तस्य आवश्यकता नास्ति। अस्तु सम्प्रति वयं गच्छामः सपदि वर यात्रां नीत्वा आगमिष्यामि। अस्तु अस्तु अवश्यम्। अम्ब अहं सम्प्रति विवाहं कर्तुं नेच्छामि। अहम् इतोपि पठितुं कामये। अहं पठित्वा शिक्षिका भवितुम् इच्छामि। सम्प्रति अलमध्ययनेन अस्माकं गृहे बालिकानां गृहात् बहिर्गत्वा कार्यकरणस्य परम्परा नास्ति। यदि मीनाया इच्छा अध्ययनस्य अस्ति तदा कृपया अनुमतिं यच्छतु। अधुना अनेकः बालिका पठितुं गच्छन्ति। पाकशालायाम् अध्ययनस्य किं प्रयोजनं? बालिकाः गृहे एव शोभन्ते न तु बहिः अटन्ति। पुनश्च अध्ययनस्य कृते धनम् अपेक्षितम्। आवश्यकता नास्ति। मम शिक्षिका कथयति यत् बोर्ड परीक्षायाम् उत्तमान् अङ्कान् ये प्राप्नुवन्ति तेभ्य छात्रेभ्य छात्रवृत्ति दीयते। सर्वकार पक्षतः। तूष्णीं भव, त्वं तव शिक्षिका च उभे एव सर्वं जानीतः इति मन्ये। सम्प्रति शृणु अवधानेन। अहं काशीरामाय वचनं दत्तवान् अस्मि अग्रिममासस्य पूर्णिमायां तव विवाहः निश्चितः काशीरामस्य पुत्रेण सह। अम्ब भवान् क्रोधं मा करोतु। त्वं मध्ये मावद। मया आजीवनं तव पुत्रीणाम् उदरपूर्तये एव कार्यं न करणीयम्। क्रमेण त्वया तिस्रः बालिकाः प्रसूताः। प्रतीयते यत् तव गर्भे चतुर्थी अपि कन्या एव। न जाने ईश्वरः कस्य पापकर्मणः कृते मां दण्डयति। इच्छा तु भवति यत् कुत्रापि गत्वा कूपे पतामि। तात तस्मादेव अहं कथयामि यत् अहं पुत्रवदेव भवतः सायिका भवितुम् इच्छामि। मम अन्तिमः निर्णयः अग्रिमे मासे तव विवाहः भविष्यति एव। अतः परं किमपि श्रोतुं नेच्छामि। तात भवान् मम विवाहं कर्तुम् इच्छति तदहं भवतः आज्ञाम् अङ्गीकरिष्यामि। परन्तु कृपया बोर्ड परीक्षायां उपस्थातुं माम् अनुमन्यताम् इति मम अन्तिमा प्रार्थना। पश्चात् यथा भवता आदेशः तथैव करिष्यामि। कथं भवान् एतादृश निष्ठुरः? अस्या प्रार्थना कथं न स्वीकरोति? भवतु, परन्तु परीक्षायाः आरम्भं यावत् गृहे एव अनया भवितव्यम्। परीक्षातः परम् अध्ययनमपि त्याज्यम्। गोपाल मङ्गल
अरे राम, विवाह से सर्वा व्यवस्था जाता न वा। सैव मम चिंता, किंचित धनम अपेक्षितम्। 100,000 रुपयकाणि। 100,000 रुपयकाणि? चिंता मास्तु, धनस्य व्यवस्थां अहं करिष्यामि। कतिपय पत्राणि तव हस्ताक्षराणि वांछन्ति, सद्येव रुप्यकाणि नयतु। आगच्छतु ते। त्वमत्र उपविश, उपविश, अहं धनम् अनुबन्धपत्रं च आनयामि। अरे अरे, उपविश, उपविश, पश्य अनुबन्धपत्रम्। अत्र सर्वं लिखितमस्ति यत् त्वं मत्सकाशात् 100,000 रुप्यकाणि स्वीकरोषि, वर्षद्वये पुनः दास्यसि च, तावत् तव कृषिक्षेत्रं मत्पार्श्वे भविष्यसि। परन्तु अरे, निक्षेपस्य आवश्यकता नास्ति, भवान् मम मित्रं। परन्तु भवतः भ्रातृजायाः विश्वासाय करोमि एतत्। अत्र हस्ताक्षराणि करोतु। अहं तु निरक्षरः, हस्ताक्षराणि न जानामि। अङ्गुष्ठचिह्नं स्वीकरोतु। आमाम्। अरे, गीतापि अत्रैव आगच्छति। गीते अत्र आगच्छ। गीते धात्रा मङ्गलेन महान् उपकारः कृतः अस्मासु। विवाहनिमित्तं 100,000 रुप्यकाणि व्याजरहितं ऋणं च ददाति एषः। धन्यवादः भ्राता। अरे अरे अरे, धन्यवादः किमर्थं? मीना ममापि पुत्रीवद् अस्ति। अतः अस्मिन् पत्रे किं लिखितम्? अरे किमपि न, अहं पठानी। अरे न न, अरे एषा भाषा वाक्यलेन लिखिता, तो न अधिगमिष्यसि। एकवारं पठानी तु। अरे अहं सुन्दरः, मम कृषिक्षेत्रस्य विक्रयं 100,000 रुप्यकाणि मङ्गलाय करोमि। इतः परं तस्मिन् कृषिक्षेत्रे मम अथवा मम परिवारस्य किञ्चिदपि अधिकारः न भविष्यति। अरे दुष्टमञ्चक, तथा किमपि नास्ति रे मित्रघातक। अरे गोपाल, अरे गोपाल, नगरात् एकं कार्यानम् आगतम्। तव गृहे ते सर्वे त्वां प्रतीक्षन्ते। त्वां तु अनन्तरं द्रक्ष्यामि। मीने, त्वया रक्षितोऽहम् अस्मात् वञ्चकात्। सम्प्रति गृहं चलाम। प्रियदर्शिकः, अहं सम्प्रति बसेडि ग्रामे, मया सह वर्तते मीना कुमारी। अस्मिन् वर्षे द्वादश बोर्ड परीक्षायाः विज्ञानवर्गे मीना सम्पूर्णेऽपि राज्ये प्रथमं स्थानं प्राप्तवती। मीनी, तव सफलता सर्वासां बालिकानां कृते प्रेरिका। एतस्याः सफलतायाः श्रेयः कस्य वर्तते? मम एतस्याः सफलतायाः श्रेयः मम गुरूणां, मम स्नेहमय्याः मातुः, विशेषतः मम पितुः वर्तते। महोदय, भवतः पुत्री सम्पूर्णेऽपि प्रदेशे प्रथमं स्थानं प्राप्तवती। अभूतपूर्व इयं सफलता। अस्य लघुग्रामस्य पुत्री अद्य कण्ठमाणिक्यवत् भासते। भवतः अभिमतं किम्? मम पुत्री, मम गौरवं मम नेत्रे उद्घाटिते। पुत्रः वा पुत्री वा, समाने एव भवतः। यावत् मीना अध्ययनं कामयते, तावत् सा अध्ययनं कुर्यात्। रक्षणीया ततः कन्या, पाठनीया प्रयत्नतः। रक्षिता पाठिता कन्या, किं किं हितं न सा